ब्रह्म संहिता। ईश्वर परमा कृष्ण सच्चिदानंद विग्रह अनादिर आदिर गोविंद सर्वकारण कारणम् चिन्तामणि प्रकर सद्मशुकल्पवृक्षा लक्षावृतेषु सुरभिरभिपालयन्तम् लक्ष्मी सहस्रसदसम्भ्रमसेव्यमानम् गोविन्दमादिपुरुषम् तमहं भजामि। वेणुं क्वणन्दमरविन्ददलायताक्षम् बर्हावदं समसिदाम्बुदसुन्दराङ्गम् कन्दर्पकोटिकमनीयविशेषशोभम् गोविन्दमादिपुरुषम् तमहं भजामि। आलोलचन्द्रकलसत्वनमाल्यवंसी रत्नागदं प्रणयकेलिकलाविलासम् श्यामं त्रिभङ्गललितं नियतप्रकाशम् गोविन्दमादिपुरुषम् तमहं भजामि। अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सत् उज्ज्वल विग्रहस्य गोविन्दमादिपुरुषम् तमहं भजामि। अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषम् तमहं भजामि। पन्तास्तु कोटिसदवत्स्रसम्प्रखं यो वायोरथापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्प्रपदसीम्य अविचिन्त्य तत्त्वे गोविन्दमादिपुरुषम् तमहं भजामि। एकोऽप्यसौ रचयितुं जगदण्डकोटिम् यच्छक्तिरस्ति जगदण्डचयायतन्तः अण्टान्तरस्थपरमाणुचयान्तरस्थम् गोविन्दमादिपुरुषम् तमहं भजामि। यद्भावभावितधियो मनुजास्तथैव सम्प्राप्य रूपमहिमासनयानभूषाः शुक्तैर्यमेव निगमप्रतितैस्तुवन्ति गोविन्दमादिपुरुषम् तमहं भजामि। आनन्दचिन्मयरसप्रतिभाविताभिस्ताभिर्य निजरूपतया कलाभिः गोलोक एव निवसत् अखिलात्मभूतो गोविन्दमादिपुरुषम् तमहं भजामि। प्रेमाञ्जनच्चुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपम् गोविन्दमादिपुरुषम् तमहं भजामि। रामादिमूर्तिषु कलानियमेन तिष्ठन् नानावतारमकरोद्भुवनेषु किन्तु कृष्णः स्वयं समभवत् परमपुमान् यो गोविन्दमादिपुरुषम् तमहं भजामि। यस्य प्रभा प्रभवतो जगदण्डकोटि कोटिष्व अशेषवसुधादिविभूतिभिन्नम् तद्ब्रह्मनिष्कलमनन्तमशेषभूतम् गोविन्दमादिपुरुषम् तमहं भजामि। माया हि यस्य जगदण्डशतानि सूते त्रैगुण्य तद्विषयवेदवितायमाना सत्त्वावलम्बि परसत्त्वं विशुद्धसत्त्वं
गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसात्मतया मनस्सो यः प्राणिनां प्रतिपलन् स्मरतान् उपेत्य लीलायितेन भुवनानि जयत्यजस्रम् गोविन्दम् आदिपुरुषं तमहं भजामि गोलोकनाम्नि निजतां नितले च तस्य देवी महेशहरिदामसुतेषु तेषु ते प्रभावनिचया विहिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलयसाधनशक्तिरेखा चायेव यस्य भुवनानि बिभर्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दधिविकारविशेषयोगात् सञ्जायते न हि ततः पृथगस्ति हेतोः यः सम्बुधामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपार्चिरेव हि दशान्तरम् अभ्युपेत्य दीपायते विवृतहेतु समानधर्म यस्तादृगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यः कारणार्णवजले भजति स्म योग निद्रामनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिश्वसितकालमथावलम्ब्य जीवन्ति लोमबिलजा जगदण्डनाथाः विष्णुर्महान् स इह यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वान् यथा स्म सकलेषु निजेषु तेजः स्वीयं कियत् प्रकटयत्यपि तत्त्वदत्र ब्रह्मा एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भ द्वन्द्वे प्रणामसमये स गणाधिराजः विघ्नान् विहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्मही गगनमम्बुमरुद्दिशश्च कालस्तदात्ममनसीति जगत्त्रयानि यस्माद्भवन्ति विभवन्ति विसन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरे सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजाः यस्याज्ञया प्रमदिसंहृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोतपापनिचयश्रुतयस्तपांसि ब्राह्मादिकीटपदकावदयश्च जीवाः यत्तत्तमात्र विभव प्रकटप्रभावां गोविन्दमादिपुरुषं तमहं भजामि यस्त्विन्द्रगोपमदवेन्द्रमहोस्वकर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिभाजां गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसगजप्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावैः सञ्चिन्त्य तस्य सदृशीं तनुमापुरेथे
गोविन्दमादिपुरुषं तमहं भजामि। श्रियकान्त परमपुरुष कल्पतरवो द्रमा भूमश्चन्तामणि गणमयी तोयममृतं कथागानं नाट्यं कमनमभिवंसि प्रियसखे चिदानन्दं ज्योति परमपि तथा स्वात्यमपि च स यत्र क्षीराब्धश्रवति सुरभीभ्यश्च सुमहान् निमेषार्धाख्यो वा व्रजति न हि यत्राभिसमयः भजे श्वेतद्वीपं तमहमिह गोलोकमिति यं विदन्तस्ते शन्तक्षिदि विरलचारा कतिपये। श्री ब्रह्म संहिता संपूर्णम्।